सारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां या प्रापणे प्रापणे अर्थे या धातुः प्रयुज्यते। स्वरः अनुदात्तः इति मन्ये। प्रापणं नाम गमनम् इत्यर्थः। इत् नास्ति, अनुदात्तः। प्रापणं नाम गमनम् इत्यर्थः। या धातुः गमनार्थे प्रयुज्यते, गत्यर्थे प्रयुज्यते। गत्यर्थकोऽयं धातु। अतः शप् या शप् किं भवेत्? लट् तिप्, सॉरी तिप् कर्तरि शप् या शप् तिप्। या धातुः अदादिगणे पठितः तस्मात् शपः लुक्। अधिप्रभृतिभ्यः शपः इति शपः लुक्। अधुना किं भवेत्? याति, यातः, यान्ति, यासि, याथः, याथ, यामि, यावः, यामः। एवं लट् लिटः स्थाने नल्। या या अत्र आकारान्तः धातुः। अयं धातुः आकारान्तः। आकारान्ताद् धातोः परस्य नलः स्थाने कः आदेशो भवेत्? आत औनलः। आत औनलः इति सूत्रम्। पठतु सूत्रम्। या औ, या औ। अत्र ह्रस्वः या औ अभ्यासस्य ह्रस्वः। वृद्धिः ययौ इति भवेत्। धातोः नल् औकार आदेशः स्यात्। नलः, नलः इत्यस्ति खलु। आकारान्ताद् धातोः परस्य नलः स्थाने औ आदेशो भवेत्। औकारः आदेशो भवेत्। आत औनलः। ययौ भवन्ति। भ्वादिगणे पापानि इति धातुः अस्माभिर्विचारितः। तस्य यथा लिट् रूपाणि भवन्ति तथैव प्रायः
अस्यापि भवेयुः। पपौ पपौ ययौ या अतुस् या अतुस् किं भवेत्? आतो लोप इति च सूत्रं पठतु। आतो लोप इति च अजाद्योः आर्धधातुकयोः किङिति योः परयोः आतोः लोपः। अजाद्योः आर्धधातुकयोः कृङिदिटोः परयोः आकारान्तस्य अङ्गस्य अन्त्यस्य लोपो भवति इति। आतो लोप इति च य अतुस् ययतुः इति भवेत्। ययौ ययतुः ययुः ययौ ययतुः ययुः। मध्यमपुरुषे किं भवेत्? ययिथ। तत्र इड इट् धातोः अनुदात्तत्वं वर्तते। एका च उपदेशे अनुदात्तादिति इन्निषेधो वर्तते। किन्तु इन्निषेधे सत्यपि क्रादिनियमात् अस्य इट् भवेत्, लिटि इट् भवेत्। किन्तु थलि किं भवेत्? थलि भारद्वाजनियमात् विकल्पेन इट् भवेत्। ययाथ इडभावपक्षे ययाथ इति भवेत्, इट् पक्षे ययिथ इति। ययथुः यय, ययौ ययिव ययिम। अत्र उत्तमपुरुषे एकवचने रूपद्वयं न स्यात्। तत्र वृद्धिः वा गुणो वा न भवेत्। एकमेव रूपं स्यात्। यद्यपि नलुत्तमो वा इति नित्वविकल्पः वर्तते, किन्तु नित्वस्य कार्यं किमपि न दृश्यते। तस्मात् रूपम् एकमेव रूपं स्यात्। ययौ ययिव ययिम इति। प्रायः अन्यत्र सर्वत्र अस्माभिः अन्येषु धातुषु रूपद्वयं दृष्टम् उत्तमपुरुषे नलि। लुट् या याता इति भवेत्। याता यातारौ यातारः। अत्र इड् न भवेत्। याता यातारौ यातारः। यातासि यातास्थः यातास्थ यातास्मि यातास्वः यातास्मः। लृट् यास्यति यास्यतः यास्यन्ति यास्यसि यास्यथः यास्यथ यास्यामि यास्यावः यास्यामः एवं भवेयुः। लङ् न लोट् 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 रूपं किं भवेत्? यातु यातु यातात् इति। आशीर्लोटि यातात् इति। यातां यान्तु याहि इति भवेत्। मध्यमपुरुषे याहि। तत्र हेः लुक् न भवति। याहि याहि माधव याहि केशव याहि यातं यात यामि यावः यामः। न यातु यातां यान्तु यानि यानि याव याम यानि याव याम। लङ् लकारः अत्र लङ् लङ् न लोट्। अस्माभिः लोट् पूर्वं दृष्टं। लोट् यातु इति लोट्।
या तो लङ् लङ् लोटः परः लङ् शैव इति लङः शाकटायनस्यैव एव लङः शाकटायनस्य एव नंबर 34111 किम् अनुवर्तते आतः आतः झेः झेः जुस् प्रत्ययः परस्य अधिकम् धातोः परश्च आतः इति धातोः इत्यस्य विशेषणं तस्मात् आतः धातोः इति भवेत् आतः धातोः इत्यत्र तदन्तविधिः आकारान्ताद् धातोः इति भवेत् आदन्ताद् धातोः परस्य झे लङः लङः झेः स्थाने जुस् आदेशः जुस् प्रत्ययः आदेशः शाकटायनस्य एव एव मतेन आदन्ताद् धातोः परस्य झेः स्थाने लङः झेः स्थाने सर्वेषां झेः स्थाने न भवति लङादेशः लङस्य लङः स्थाने यः झि प्रत्ययः आदिष्टः तस्य स्थाने जुस् आदेशः भवति इति शाकटायनस्य मतम् पाणिनेर्मतं न अन्येषाम् आचार्याणां मतेन जुस् आदेशः न भवेत् किन्तु शाकटायनस्य मतेन जुस् भवेत् तस्माद् विकल्पः कस्यचिदाचार्यस्य मतेन एवं स्यात् कस्यचित् तथा स्यादिति चेत् उभावपि भवेताम् तस्माद् विकल्पः सिद्धः तदेवात्रोक्तं विकल्पेन वा इति पठतु लङः शाकटायनस्यैव लङः शाकटायनस्य एव आदन्तात् परस्य लङो झेः जुस् वा स्यात् वा स्यात् वा नाम शाकटायनस्य मतेन तथा भवति तस्माद् विकल्पः याति तिपः इकारस्य लोपः इतश्च इति यात् शप् शब् लुक् अयात् अयातां द्विवचने अयाताम् बहु या झि
तिप्तस्य जी शाकटायनस्य मतेन झेः स्थाने जुस् या जुस् जुस् इत्यत्र प्रत्ययस्य आदिः जकारः इत् चुटु इति तस्मात् उस् एव शिष्टः शप् शप् लुक् या शप् शप् लुक् तो पूर्वमेव अभूत् या उस् अत्र उस्य पदान्तादिति सूत्रं वर्तते उस्य पदान्तात् पठतु सूत्रम् उस्य पदान्तात् पूर्वं दृष्टम् अस्माभिः युस् इति भवेत् अट् अडागमः अयुः अयुः इति भवेत् अकार उसी पररूपम् एकादशः अपदान्तात् अकारात् अकारात् उसी उसी पररूपम् एकादेशः अपदान्तः अकारः वर्तते अवर्णः अकारः नाम अत्र अवर्णः ग्राह्यः अपदान्तः आकारः अवर्णः वर्तते अवर्णात् परः उस् वर्तते उसी परे पररूपं नाम उकारः एकादेशो भवति तस्मात् युस् इति भवेत् अडागमः अयुस् ऋत्वविसर्गौ अयुः एवं शाकटायनस्य मतेन अन्येषाम् आचार्याणां मतेन झि एव झोन्तः इति अयान् इति भवेत् अयान् इति भवेत् आदेशः अन्ति इति भवेत् तत्र इतश्च इति इकारस्य लोपः यान्त इति भवेत् अयान्त संयोगान्तस्य लोपः इति तकारस्य लोपः अयान् अयाः अयातम् अयात अयाम् अयाव अयाम या विधिलिङ् लिङ्गः स्थाने तिप् इतश्च इति इकारस्य लोपः यात् यासुट् परस्मैपदेषु दात्तो ङिच्च इति यासुडागमः या यास् लिङ्गस्य लोपोऽनन्त्यस्य इति सकारस्य लोपः अत्रापि किं भवेत् शप् शप् लुक् एतत् सर्वम् अवगन्तव्यम् अस्यापि परस्मै किं सार्वधातुकसंज्ञा वर्तते तस्मात् कर्तरि सार्वधातुके शप् शपः लुक् ततः परं यासुडागमः लिङ्गस्य लोपोऽनन्त्यस्य इति सकारस्य लोपः यायात् इति भवेत् यायात् यायातां यायुः इति भवेत् यायुः उस् झेर्जुस् झेर्जुस् उस्य पदान्तात् इति यायुः इति भवेत् यायात् यायातां यायुः यायाः यायातं यायात यायां यायाव यायाम एवं विधिलिङ्ग रूपाणि आशीर्लिङि किं भवेत् सियुट्टु आत्मनेपदेशः या
तिप् अत्र आर्धधातुकं भवेत्। लिङाशिषि इति आर्धधातुकसंज्ञा, तस्मात् शप् वा शब्लुक् वा न भवेताम्। इतश्च इति इकारस्य लोपः। यासुट् किदाशिषि यास् अत्र स्कोस् संयोगाद्योरन्ते च इति सकारस्य लोपः। यायात् इत्येव भवेत्। यायात्, किन्तु द्विवचने यायास्ताम् इति, तत्र सकारस्य लोपो न भवति। यायासुः, यायात्, यायास्तां, यायासुः, यायाः, यायास्तं, यायास्त, यायासं, यायास्व, यायास्म। लुङ् लकार। तिप् इतश्च इति तकारस्य लोपः। अत्र शप् न भवेत्। लुङः परे शपः अपवादः। सिच् चलि वर्तते, चलि, तस्मात् शप् न भवति। या चलि लुङि इति चलि प्रत्ययः। चलेः सिच् इति चलि इत्यस्य सिच् आदेशः। सिच् इति सकारः। अधुना किञ्चित् सूत्रं वर्तते। यमरमनमातां सक् च इति। यम रम नम आतां सक् च। पठतु। येषां सप् स्यादेभ्यः सिच् लिट् स्यात् परस्मैपदेषु। येषां सक् स्यात् एभ्यः सिच् लिट् स्यात् परस्मैपदेषु। सिच् सिचः इट् स्यात् परस्मैपदेषु इति। अत्र सिच् इत्यस्य इडागमो भवति। युगपदे वा या इत्यस्य सक् आगमः। या सक्, या इत्यस्य सक् आगमः। आद्यन्तौ टकितौ इति कित्, तस्मात् अन्तादेशो भवति। सिचः इडागमः, टित्वात् आद्यवयवः। यास् इस् त। अत्र अस्ति सिचो प्रक्ते इति ईडागमः। इति ईडागमः। या यास् इस् ईत् इति। इट ईटि इति सकारस्य लोपः। सिचः लोपः। सवर्णदीर्घोऽपि भवति। ई सवर्णदीर्घः। लुङ् लङ् लृङ् ष्वडुदात्तः इति अडागमः। अयासीद् इति भवेत्। अयासीत्, अयासीत् इति। द्विवचनेपि सक् भवति। सर्वत्रापि सर्वेष्वपि रूपेषु सक् भवति। सक् इट् च भवेताम्। अयासिष्टाम्, अयासिषुः, अयासीः, अयासिष्टम्, अयासिष्ट,
अयासिषम् अयासिष्व अयासिष्म। अयासीत् अयासिष्टाम् अयासिषुः अयासीः अयासिष्टम् अयासिष्ट अयासिषम् अयासिष्व अयासिष्म। लृङ् अयास्यत् अयास्यताम् अयास्यन् एवं रूपाणि स्युः। प्रायः एवमेव अन्येपि आकारान्ताः धातवः वर्तन्ते अस्मिन्नेव गणे। वागतिगन्धनयोः अस्यापि रूपाणि प्रायः या धातुवत् एव भवेयुः। वागतिगन्धनयोः वा धातुः गत्यर्थे अपि प्रयुज्यते, गन्धनार्थे अपि प्रयुज्यते। भादीप्तौ भा धातुः दीप्तौ भाति प्रकाशते। स्नाशौचे स्नाति। शापाके द्राकुत्सायां गतौ। प्सा भक्षणे रादाने ला आदाने दाप लवने पारक्षणे पारक्षणे धातुः पाति। हरिः लोकान् पाति एवं पपौ पाति। ख्या प्रकथने अयं सार्वधातुक एव प्रयोक्तव्यः। अयं ख्या धातुः सार्वधातुके एव प्रयोक्तव्यः। आर्धधातुके परे अस्य प्रयोगः न भवति। तन्नाम लिट् रूपम् अस्य न स्यात्। लिट् तु आर्धधातुकं, लटि एव प्रयोक्तव्यः। लट् अन्यत् किं सार्वधातुकं कुत्र भवेत्? लङ् लोट् लट् लोट् लङ् विधिलिङ् एतावदेव। अन्यत्र सर्वत्रापि न, सार्वधातुके एव प्रयोक्तव्यः। इतः परं विदज्ञाने धातुः वेत्ति। वेत्ति नाम जानाति इत्यर्थः। विद्या वेत्ति, वेदः वेदनम् एतानि सर्वाण्यपि रूपाणि विदधातोः एव। कः विद इत्यस्ति अकारः उदात्तः उदात्तेत्। उदात्तेत्वात् धातोः परस्मैपदं भवेत्। आत्मनेपदनिमित्तं किञ्चित् नास्ति। स्वरितनितः कर्तृभिप्राये क्रियाफले अनुदात्तनित आत्मनेपदम्। आत्मनेपदनिमित्ताभावात् धातुः परस्मैपदी। धातोः परस्मैपदं भवति। परस्मैपदानि प्रत्ययाः भवन्ति। तत्तु उदात्तेत्वात् ज्ञायते। धातोः स्वरः उदात्तः, तेन किं ज्ञायते? धातोः इट् न भवति इति वा भवति इति वा? इट् भवेत्।
एकाच उपदेशे अनुदात्तादिति इन् निषेधः। अनुदात्तत्व अभावात् इट् निषेधः नास्ति। तस्मात् धातुः सेट्। एतस्मात् धातोः सर्वत्रापि वलादौ आर्धधातुके इट् भवेत् इति ज्ञायते उदात्तत्वेन। विदज्ञानी विद लटि किंचित् सूत्रम् अपेक्षितं। विदो लटो वा विदः लटः विदः इति पंचम्यन्तं, लटः इति षष्ठ्यन्तं, वा इति अव्ययम्। नंबर 83 किम् अनुवर् परस्मैपदानां नल् नलतुसुस् स्थलथुस नल्वमाः। नल्वमाः इति एकं पदं। किं धातोः प्रत्ययः परश्च विदः धातोः परः लटः परस्मैपदानां लटः परस्मैपदानां स्थाने नल् आदेशाः भवन्ति। वा भवन्ति। विदः धातोः परः किं वर्तते? लट्। लटः स्थाने ये परस्मैपदाः आदिष्टाः वर्तन्ते, यानि परस्मैपदानि आदिष्टानि वर्तन्ते। परस्मैपदं नाम किं? तिप् तस् झि सिप् थस् थ मिप् वस् मस् एते आदिष्टाः भवन्ति आदौ। तेषां स्थाने, तेषां परस्मैपदानां स्थाने नलादयः विकल्पेन आदेशा भवन्ति। लटः स्थाने परस्मैपदं, परस्मैपदस्य स्थाने नलादयः आदेशा भवेयुः। लटः परस्मैपदानां स्थाने नाम लटः स्थाने ये परस्मैपदानि आदिष्टानि भवन्ति तेषां स्थाने नल् अतुस् उस् थल् अथुस् अ नल् व म ये लिटि प्रायः आदिष्टा भवन्ति सर्वत्र, ते अत्रापि आदेशाः भवन्ति विकल्पेन। अत्र तु विकल्पः। विदो वेत्तेः विद धातुः ष्टिप् निर्देशः। विद ष्टिप् इक्ष्टिपौ धातु निर्देशे इति यदा कदाचिदपि
धातुनिर्देशः क्रियते चेत् धातुनिर्देशसमये इक् प्रत्ययः ष्टिप् प्रत्ययः एतौ द्वौ कृत् प्रत्ययौ विधीयेते। विद प्लस इक् विधिः इति भवति। तदेव विद, अत्र तु प्रत्ययः नास्ति। विदः इति प्रत्ययं विनैव कृतं, धातोः रूपमेव स्वीकृत्य। किन्तु अन्यत्र कदाचित् वेत्तेः यदि ष्टिप् प्रत्ययः क्रियते वेत्तिः वेत्तिः इति भवेत्। इक् प्रत्ययः क्रियते चेत् विधिः इति भवेत्, विदेः एवं भवेत्। वेत्तेः नाम विदधातोः इत्यर्थः। ष्टिप् प्रत्ययस्य अन्यः कोऽप्यर्थः नास्ति, विदधातुः इत्येव। विदधातोः वेत्तेः। लटः स्थाने, लटः परस्मैपदानां नाम लटः स्थाने आदिष्टानां परस्मैपदानां नलादयः नल् अतुस् उस् थल् अथुस् अ नल् व म एते नलादयः। एते नलादयः वा स्युः विकल्पेन आदेशा भवन्ति। लिटः स्थाने नलादयः भवन्ति। लिटः स्थाने ये परस्मैपदाः वर्तन्ते तेषां स्थाने नलादयः भवन्ति, किन्तु अत्र लटः स्थाने अपि विकल्पेन भवन्ति। विद लट् विदः लटः स्थाने तिबादयः भवेयुः। विद तिप् शप् सार्वधातुके शप् कर्तरि शप् शपः लुक् अधिप्रभृतिभ्यः शपः इति शपः लुक्। एतत् सर्वं कृत्वा अग्रे विदो लटो वा इति अस्य लडादेशस्य परस्मैपदस्य स्थाने विकल्पेन नल् आदेशो भवति। विद नल् नल् इत्यस्य लकारः इत् नकारश्च इत् अ। विद अ इति भवति। इदं पित् सार्वधातुकम्। सार्वधातुकम् अत्र लिड्वत् आर्धधातुकसंज्ञा नास्ति, इदमपि सार्वधातुकमेव। अस्यापि पित्वं वर्तते, अस्यापि सार्वधातुकसंज्ञा वर्तते। तस्मात् पुगन्तलघूपधस्य च इति अस्य इकारस्य स्थाने गुणः भवेत्। लघूपधः वर्तते, उपधा इकारः लघुः। तस्मात् गुणः वेद अ वेद इति भवेत्। वेद वेद इति अत्र तिङन्तं रूपं। वेदः इत्यर्थः नास्ति। वेद वेद नाम जानाति इत्यर्थः।
ब्रह्म वेद ब्रह्मैव भवति मुण्डकोपनिषदि वर्तते। सयोः वै तत् परमं ब्रह्म वेद ब्रह्मैव भवति नास्या ब्रह्मवित् कुले भवति। विद तस् तसः स्थाने अतुस् विद अतुस्। अत्र अतुस् इति अपित् सार्वधातुकम्। सार्वधातुकम् अपित् ङित्। अस्य ङित्वात् गुणनिषेधो भवति। पुगन्तलघुपधस्य च इति प्राप्तः गुणः कङिति च इत्यनेन निषिध्यते। तस्मात् विदतुः इति भवेत्। वेद विदतुः विदुः। वेद विदतुः विदुः। विदुः। विद थल अत्र इड् भवेद्वा न वा? इट् न भवेत्। कस्माद् इड् न भवेत्? अस्य आर्धधातुकसंज्ञा नास्ति। इदं सार्वधातुकम्। आर्धधातुकस्य इड्वलादेः आर्धधातुकस्य वलादेः प्रत्ययस्य इड् भवति, किन्तु अत्र सार्वधातुकत्वं नास्ति, तस्माद् इडागमः न भवेत्। किन्तु अस्य पित्वात् उपधागुणः भवति। पुगन्तलघुपधस्य च इति इकारस्य गुणः। वेद थ वेद थ अत्र किं स्यात्? खरि च इति झल् झलः चर् घरि च। दकारस्य स्थाने तकारः। वेत्थ वेत्थ विदथुः विद। उत्तमपुरुषे वेद वेद इत्येव भवेत्। वेद विद्व विद्म वम विद्व विद्म। वेद विदतुः विदुः वेत्थ विदथुः विद वेद विद्व विद्म। एवं नलाद्यादेशपक्षे एवं रूपाणि, नलाद्यादेश अभावपक्षे तमो वापिकः, आदेशाभावपक्षे अन्यानि रूपाणि भवेयुः। औत्सर्गिकाण्येव रूपाणि भवेयुः। विद तिप् अत्र शप् शप्लुक् अस्य गुणः इकारस्य गुणः। वेद ति खरि च वेत्ति वेत्ति। शिशुर्वेत्ति पशुर्वेत्ति शिशुर्वेत्ति पशुर्वेत्ति वेत्ति गानरसं फणिः। शिशुः गानरसं वेत्ति, पशुः अपि वेत्ति, फणिः अपि वेत्ति। फणिः नाम सर्पः। वेत्ति
वित्तः इति भवेत् द्विवचने। वित्तः, विद तः खरिच वित्तः। विदन्ति, वेत्ति वित्तः विदन्ति। वेत्सि, वित्थः वित्थ। वेद्मि, विद्वः विद्मः। वेत्ति वित्तः विदन्ति, वेत्सि वित्थः वित्थ, वेद्मि विद्वः विद्मः। एवं लटि रूपाणि नलाद्यभावे एवं रूपाणि भवन्ति। लिटि विकल्पेन आम् प्रत्ययः भवति। आम् प्रत्यये सति किं भवेत्? कृञ्चानुप्रयुज्यते लिटि इति अनुप्रयोगः भवेत्। उषविदजागृभ्यः अन्यतरस्याम् इति सूत्रम्। उषविदजागृभ्यः अन्यतरस्याम्। नंबर 3:138. लिटि आम् प्रत्ययः धातोः परश्च उष विद जागृभ्यः पंचमी बहुवचनं धातुभ्यः धातोः इत्यस्य विशेषणमिदं। तस्मात् वचनव्यत्ययेन धातुभ्यः इति भवेत्। धातुभ्यः अन्यतरस्याम् आम् प्रत्ययः धातुभ्यः परः परः आम् प्रत्ययः लिटि परे अन्यतरस्याम्। अन्यतरस्याम् नाम विकल्पेन इत्यर्थः। उषविदजागृभ्यः एते त्रयः धातवः वर्तन्ते। उषधातुः, उषदाहे इति धातुः, विदधातुः विदज्ञाने, जागृ इति धातुः। एतेभ्यः धातुभ्यः लिटि परे विकल्पेन आम् प्रत्ययः भवति। यथा अस्माभिः गुपु तत्र तु आय प्रत्ययादूर्ध्वं परः आम् प्रत्ययः अभूत्। एधधातुः इजादेश्च गुरुमतो नृच्छः इति एधधातोः आम् प्रत्ययः। तथैव अत्रापि विकल्पेन आम् प्रत्ययो भवति। पश्यतु सूत्रम्। उषविदजागृभ्योऽन्यतरस्याम् उषविदजागृभ्योऽन्यतरस्याम् एभ्यः लिटि आम् वा स्यात्। एभ्यः लिटि आम् वा स्यात्। लिट विद लिट
लिटि परे विकल्पेन आम भवति उषविदजागृभ्योऽन्यतरस्याम् इति आम विद अत्र पश्यतु विद आम लिट् यदि विद धातोः आम क्रियते तदा किं स्यात् आम इति आर्धधातुकम् अस्य आर्धधातुकसंज्ञा वर्तते वा न वा वर्तते धातोः इति अधिकारे धातोः इति विहितः प्रत्ययः तिंशित् न भवति तिंशित् भिन्नः प्रत्ययः आर्धधातुकम् आम इति आर्धधातुकम् अस्य आर्धधातुकत्वात् पुगन्तलघूपधस्य च इति गुणः प्राप्तः विद इत्यस्य इकारस्य गुणः प्राप्तः किन्तु अत्र अस्माकं गुणः न इष्टः अत्र गुणः न इष्टः यदि गुणः क्रियते तर्हि अनिष्टं रूपं सिद्ध्येत तस्मात् गुणः अस्माभिर्वारणीयः तदर्थम् आचार्यैः काचित् व्यवस्था क्रियते गुणवारणार्थम् अत्र सूत्रं यदा उक्तं तदा विद इति उक्तं विद इति नोक्तं विद इत्युक्तं विद इति अकारान्तः उक्तः यस्मादत्र विद इति अकारान्तः उक्तः तस्मात् अत्रापि यदा आम प्रत्ययः क्रियते तदा विद इति अकारान्तः भवति विद इत्ययं विद इति भवेत् विद इत्यस्य स्थाने विद इति अकारान्तः प्रयोक्तव्यः एवं ज्ञाप्यते यदि अयम् अकारान्तः तदा किं भवेत् अतो लोपः इति सूत्रं वर्तते अतो लोपः इति अस्य अकारस्य लोपो भवेत् भूयोपि विद इत्येव भवेत् किन्तु अत्र अकारस्य लोपो वर्तते तस्य लोपस्य स्थानिवद्भावः स्यात् लोपस्य स्थानिवद्भावः स्यात् तस्मात् पुगन्तलघूपधस्य च इति गुणः न भवेत् तथा अस्माभिः गुणः निवार्यते तस्य अकारलोपस्य स्थानिवद्भावः केन सूत्रेण भवति इति चेत् अचः परस्मिन् पूर्वविधौ अचः परस्मिन् पूर्वविधौ एतत् सूत्रम् अस्माभिः न दृष्टम् अग्रे दृश्यते कदाचित् इति अकारलोपस्य स्थानिवद्भावः तस्मात् पुगन्तलघूपधस्य च इति इकारस्य गुणादेशो न भवति
न भवति। पश्यतु तत्र कौमुद्यां किञ्चित् लिखितं विदेहे अदन्तत्वप्रतिज्ञानात् आमि न गुणः। विदेहे अदन्तत्वप्रतिज्ञानात् सूत्रे विदधातुः अकारान्तः प्रतिज्ञातो वर्तते, अकारान्तः निर्दिष्टो वर्तते। तस्मात् किं ज्ञायते इति चेत् अत्र विद इति अकारान्तः स्वीकार्यः इति। विदेहे अकारान्तत्वप्रतिज्ञानात् आमि गुणो न भवति। अस्य प्रयोजनमिदमेव, आमि गुणः न भवेदिति। अत्र टिप्पणी किञ्चित् वर्तते, आं सन्निधौ निपातनादित्यर्थः। अकारान्तत्वप्रतिज्ञानं नाम आं सन्निधौ अकारान्तत्वस्य निपातनं क्रियते। निपातनं नाम किं? निपातनं नाम शास्त्रं विनैव शास्त्रे अनुपदिष्टम् अपि किञ्चित् कार्यं, शास्त्रेण अविहितम् अपि किञ्चित् कार्यं सिद्धवत् निर्दिश्यते। यथा रेडीमेड इति कथ्यते। यदि इदं वस्त्रं, वस्त्रस्य रचनं कथं करणीयम् इति यदि कोऽपि वदति तर्हि कर्तुं शक्यते अस्माभिः, किन्तु कानिचन वस्त्राणि अस्माभिर्न क्रियते, तत्तु क्रियते। आपणेषु सिद्धं वर्तते, आपणेषु सिद्धं वस्त्रमेव तत्र विक्रीयते। तथैव पाणिनिना अपि कानिचन रूपाणि विधीयन्ते। अत्र अयम् आदेशः क्रियते, अयं प्रत्ययः क्रियते इति। किन्तु कानिचन रूपाणि पृथक् विधानं विनैव सिद्धवत् प्रदर्श्यन्ते। एवं सिद्धवत् प्रदर्शनमेव निपातनम् इति कथ्यते। अवगम्यते इति मन्ये। तथैव अत्रापि अकारान्तत्वं तस्य निपात्यते। विद इति अकारान्तत्वं निपात्यते। निपात्यते नाम सिद्धवत् पाणिनिना दीयते। अस्य अकारान्तत्वं कथं भवति इति पृच्छ्यते चेत् तस्य शास्त्रं किञ्चित् नास्ति, तस्य विधानं किञ्चित् नास्ति। केन सूत्रेण भवति इति वक्तुं न शक्यते। भवेदिति सिद्धवत् पाणिनिना निर्दिश्यते। इदमेव निपातनम् इति कथ्यते। विधानं विनैव, पृथक् विधानं विनैव सिद्धवत् कस्यचित् कार्यस्य निर्देशः। आकारान्तत्वं निपात्यते। कदा निपात्यते? आं सन्निधौ। आं सन्निधौ नाम यदा आं भवति तदा अकारान्तत्वम् अपि भवेत् इति निपातनात् ज्ञायते। आं सन्निधौ निपातनादित्यर्थः। तेन आं सन्निधाने एव अतो लोपस्य स्थानिवद्भावेन न गुणः। तदा अतो लोपः भवेत्, किन्तु अतो लोपस्य स्थानिवद्भावः अपि भवेत्। तस्मात् गुणः पुगन्तलघूपधस्य च इति गुणः न भवेत्।
आमः असन्निधाने तु यदा आम् न भवति तदा अकारान्तत्वं नास्ति, तदा तु गुणः भवेदेव। वेदिता अन्यत्र यदा आम् न भवति तदा अकारान्तत्वं नास्ति, तदा गुणः भवेत् पुगन्तलघुपदस्य च इति, यथा पूर्वं दृष्टमस्माभिः वेत्था इति। तदेवात्रोक्तं विदेह अदन्तत्वप्रतिज्ञानात्, नाम अदन्तत्वनिपातनादित्यर्थः। आमि न गुणः, आमि गुणः न भवति, तस्मात् विद आम् विदाम् इत्येव भवेत्। आम् लिट् विदाम् लिट्। अत्र आमः इति सूत्रं भवति। आमः, आमः परस्य लुक्, आमः परः यः प्रत्ययः भवति तस्य लुक्, अत्र लिट् इत्यस्य लुक्। विदाम्, लिट् इत्यस्य, लिट् प्रत्ययस्य कृत्संज्ञा वर्तते। लिट् इत्यपि कृत् प्रत्ययः एव, पूर्वम् अस्माभिः दृष्टम्। तस्मादस्य कृदन्तत्वं वर्तते। विदाम् इति कृदन्तः, कृदन्तः शब्दः, कृदन्तत्वात् अस्य प्रातिपदिकत्वं भवति। प्रातिपदिकत्वात् ज्ञाप्रातिपदिकादिति सुप्। सु इत्यस्यापि लोपो भवेत्। कथं लोपो भवेत्? आमः इत्येव, पुनरपि भूयोपि आमः इति लुक् भवेत्। विदाम्, अस्य पदत्वं भवति। सुपः लुक्, सुबन्तं पदं, सुप्तिङन्तं पदम् इति अस्य पदसंज्ञा वर्तते। अग्रेपि किञ्चित् भवेत्, तत् किं भवति इति अग्रे पश्यामः। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।